चतुर्थस्कन्धः अथ अष्टमोऽध्यायः फ्रम् श्लोका 11 नवत्सर्पतेर्दृष्ट्यम् भवानारोढुमर्हति न गृहीतो मया यत्त्वम् कुक्षावपि नृपात्मजः बालोऽसि बतन आत्मानम् अन्यस्त्रीगर्भसम्भृतम् नूनं वेद भवान्यस्य दुर्लभेर्ते मनोरथः तपसा आराध्य पुरुषम् तस्यैवानुग्रहेण मे गर्भे त्वं साधयात्मानम् यदीक्षसि नृपासनम् मैत्रेय उवाच मातुः सपत्न्या सदुरुक्तिविद्धः स्वतन्रुषा दण्डहतो यथायिः कृत्वा विशन्तं पितरं सन्नवाचम् जगाम मातुः प्ररुदन् सकाशम् तं निष्पसन्तं स्फुरिताधरुष्टम् सुनीतिरुत्सङ्ग उदूह्य बालम् निशम्य तत्पौरमुखान्नितान्तम् सा विव्यते यद्गतितं सपत्न्या अन्यस्मनन्दं दुरिताधरोषम् सुनीतिरुत्सङ्ग
सोत्सृज्य धैर्यं विललापशोकात् सोत्सृज्य धैर्यं विललापशोकदावाग्निनादावलते बबाला वाक्यं सपत्या स्मरति सरोजश्रिया दृशा बाष्पकलामुवाह दीर्घं श्वसन्ति वृजिनस्य पारम् अपश्यति बालकमाहबाला मङ्गलं तात परेषु मंस्था विन्ते जनो यत् परदुःखदस्तत् सत्यं सुरुच्या विहितं भवान् मे यद्दुर्भगाया उदरे गृहीतः तन्येन वृद्धश्च विलज्जते याम् भार्येति वा वोढुमिडस्पतिर्माम् आतिष्ठ तत्तात विमत्सरस्त्वम् उक्तं समात्रापि यदव्यलीकम् उक्तं समात्रापि यदव्यलीकम् आराधयाधोक्षजपादपद्मम् यदीक्षसेद्यासनमुत्तमो यथा यस्याङ्घ्रिपद्मं परिचर्य विश्वविभावनायात गुणाभिपत्तेः
अजोऽद्यतिष्ठत् खलु पारमेष्ठ्यम् अदंसितात्मश्वसनाभिवन्द्यम् तथा मनुर्वो भगवान् पितामहः रमेकमत्या पुरुदक्षिणैर्मखैः दृष्ट्वाभिपेदे दुरवापमन्यतो भौमं सुखं दिव्यमथापवर्ग्यम् तमेव वत्साश्रय भृत्यवत्सलम् मुमुक्षुभिर्मृग्यपदाब्जपद्धतिम् अनन्यभावे निजधर्म भाविते मनस्यवस्थाप्य भजस्व पूरुषम् नान्यं ततः पद्मपलाशलोचनात् दुःखच्छिदं ते मृगयामि कञ्चन यो मृग्यते हस्तगृहीत पद्मया प्रियेतरैरङ्गविमृग्यमानया मैत्रेय उवाच एवं सञ्जल्पितं मातुः आकर्ण्यार्थागमं वचः सन्नियम्यात्मनात्मानम् शक्रामपि तुः पुरात् नारदस्तदुपाकर्ण्य
ज्ञात्वा तस्य चिकीर्षितम् दृष्ट्वा मूर्धन्यगग्नेन पाणिना प्राह विस्मितः अहो तेज क्षत्रियाणाम् मानभङ्गम् अमृष्यताम् बालोऽप्ययं हृदा धत्ते यत् समातुरसद्वचः नारद उवाच नादुनाप्यवमानं ते सम्मानं वापि पुत्रक रक्षयाम कुमारस्य सक्तस्य क्रीडनादिषु विकल्पे विद्यमानेऽपि न हि असन्तोषहेतवः पुंसो मोहमृते भिन्ना लोके निजकर्मभिः परितुष्येत तस्तात् तावन्मात्रेण पूरुषः दैवोपसादितं यावत् वीक्ष्य ईश्वरगतिं बुधः अथ मात्रोपदिष्टेन योगेनावरुरुत्ससि यत्प्रसादं स वै पुंसाम् पुराराध्यो मतो मम मुनयः पदवीं यस्य निस्सङ्गेन उरुजन्मभिः न विदुर्मृगयन्तोऽपि तीव्रयोगसमाधिना
अतो निवर्ततामेष निर्बन्धस्तव निष्फलः प्रतिष्यति भवान् काले श्रेयसां समुपस्थिते यस्य यद्दैव विहितम् ततेन सुखदुःखयोः आत्मानं तोषयन् देहि तमसः पारमिच्छति गुणाधिकान्मुदं लिप्सेत् अनुक्रोशं गुणाधमात् अनुक्रोशं गुणाधमात् मैत्रीं समानात् अन्विच्छेन न तापैरभिभूयते न तापैरभिभूयते श्री हरये नमः। श्री हरये नमः।